ॐ श्री गणेशाय नमः। अध श्री महाकाल सन्मृत्युंजय स्तोत्रम्। नीलाद्रिशोभाचित दिव्यमूर्तिः खड्गी त्रिदण्डी शरचापहस्तः शम्भुर्महाकाल शनिः पुरारिर् जयत्यशेषासुरनाशकारी विनियोगः। ॐ अस्य श्री महाकाल सन्मृत्युंजय स्तोत्रमन्त्रस्य पिप्लादि ऋषिरनुष्टुप् छन्दो महाकाल सन्निर्देवता संबीजमायोषि शक्तिः कालपुरुषायेति कीलकम् मम कालापमृत्युनिवारणार्थे पाठे विनियोगः। ॐ महाकाल सन्मृत्युंजयाय नमः। नीलाद्रिशोभाचित दिव्यमूर्तिः खड्गो त्रिदण्डी शरचापहस्तः शम्भुर्महाकाल शनिः पुरारिर् जयत्यशेषासुरनाशकारी मेरुपृष्ठे समासीनं सामरस्ये स्थितां शिवां प्रणम्य शिरसा गौरी पृच्छति स्म जगद्धितां। पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारका अल्पमृत्युविनाशाय यत्त्वया पूर्वसूचिताम् तदेव त्वं महाबाहो लोकानां हितकारकम्। तौ मूर्तिर्प्रभेदस्य महाकालस्य साम्प्रताम् सनिर्मृत्युञ्जयस्तोत्रम् ब्रूहि मे नेत्रजन्मनः। अकालमृत्युहरणम् अपमृत्युनिवारणम् शनिमन्त्रप्रभेदायैर्तैर्युक्तां यस्तवं शुभम् प्रतीनां चतुर्यन्तां नमोन्ताम् अनुनायुताम्। श्रीशङ्कर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकम् शनिमृत्युञ्जयस्तोत्रम् प्रवक्ष्यामि तवद्धुना। सर्वमङ्गलमाङ्गल्यम् सर्वशत्रुविमर्दनम् सर्वरोगप्रशमनम् सर्वापद्निवारणम् शरीरारोग्यकरणम् आयुवृद्धिकरम् नृणाम्। यदि भक्तासि मे गौरी गोपनीयम् प्रयत्नतः गोपितां सर्वतन्त्रेषु तत्शृणुष्व महेश्वरी। ऋषिन्यासां करन्यासां देहन्यासां समाचरेत् महोग्रं मूर्धनि विन्यस्य मुखे वैवस्वतं न्यसेत् गले तु विनियस्येन्मन्दं बाहुवोर्महाग्रहं न्यसेत् हृदि न्यस्येन्महाकालं गुह्ये कृशतनं न्यसेत् जानवोत्तुण्डुचरं न्यस्य पादयोस्तु शनैश्चराम्। एवं न्यासविधिः कृत्वा पश्चात् कालात्मनः शनैः न्यासं ध्यानं प्रवक्ष्यामि तनौ सर्वार्पणेन्नरः। कल्पादियुगभेदाश्च करन्यासरूपिणः कालात्मनो नशेर्गात्रे मृत्युञ्जय नमोऽस्तु ते। मनवन्त्राणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः। भावयेत् प्रभाद्यब्दान् शीर्षे कालजिते नमः। नमस्ते नित्यसेव्याय विनश्ये दयने भ्रुवौ शौर्ये च नमस्तेस्तु कुण्डयोर्विनशेत्तून्। श्रावणं भावयेद्रक्षोर् नमः कृष्णनिभाय च महोग्राय नमो भारदम् तथा श्रवणयोर्नशेत्। नमो वैदुर्निरीक्षाय चाश्विनां विनशेन्मुखे नमो नीलमयूखाय ग्रीवायां कार्तिकं नशेत्। मार्गशीर्षनशेद्बाहुर्महारौद्राय ते नमः। ऊर्ध्वलोकनिवासाय पौषं तु हृदये नशेत्
नमः कालप्रबोधाय माघम् वोचोदिनिर्यसेत् मन्दगाय नमो मेढ्रे न्यस्येत् फाल्गुनं तथा ऊर्वयोर्न्यस्येत् चैत्रमासम् नमः स्योत्सभवाय च वैशाखं विर्येश्जान्वोर्नमः संवर्तकाय च जङ्घयोर्भावे ज्येष्ठं भैरवाय नमस्तथा आषाढां पाद्योश्चैव शनये च नमस्तथा कृष्णपक्षं च क्रूराय नमः आपदमस्तके नशेदाशीर्ष पादान्ते शुक्लपक्षं ग्रहाय च नैषेन्मूलं पादयोश्च ग्रहाय शनये नमः नमः सर्वजिते चैव तोयं सर्वाङ्गुलो न्यसेत् न्यसेद्गुल्फतयोर्विश्वं नमः शुष्कतराय च विष्णुभं भावे जङ्घु भये शिष्टतमायते जानयोद्वये धनिष्ठां च नशेत् कृष्णरुचे नमः उर्द्वये वारुणान्यसेत् कालभृते नमः पूर्वाभाद्रं नसेत् मेढ्रे जटाजूटधराय च पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा रेवतीं च नशेन्नाभो नमो मन्दचराय च गर्भदेशे नशेद्दस्त्रां नमः श्यामतराय च नमो भोगस्त्रजे नित्यं यमं स्तनयुगे नशेत् नशेषत्कृतिकां हृदये नमस्तैलप्रियाय च रोहिणीं भावे धस्ते नमस्ते खड्गधारिणे मृगं न्यशेषत्तद्वाम हस्ते त्रिदण्डो नशिताय च दक्षोर्धभावे दौद्रं नमो वै बाणधारिणे पुनर्वसुर्मूर्धिं नमो वै चापधारिणे तिष्यं नशेद्वक्षबाहो नमस्ते हरमण्डवे सार्पं नशेद्वामबाहो चोग्रचापायते नमः मघां विभावेत्कण्ठे नमस्ते भस्मधारणे मुखे नशेद्भगर्यक्ष च नमः क्रूरग्रहाय च भावेद्रक्षनाशायां मरणमाणस्य योगिने भावेद्वामनाशायां हस्तर्क्षं धारणे नमः त्वष्ट्राणं नक्षते दक्षकर्णे कृशान्नप्रियायते स्वातिं नसेद्वामकर्णे नमो ब्रह्ममयाय च विशाखां च दक्षनेत्रे नमस्ते ज्ञानदृष्टये मैत्रं नशेद्वामनेत्रे नमोऽन्धलोचनाय ते साक्रं नशेदशिरसे नमः संवर्तकाय च विषकुम्भं भावे शीर्षे सन्धुकलायते प्रीतियोगं भ्रवो सन्धौ महामन्दं नमोऽस्तुते नेत्रयोः सन्धावायुष्मा योगं भीष्मायते नमः सौभाग्यं भावे नाशा सन्धुलानशलाय च शोभनं भावेत्कर्णे सन्धुप्रिण्यात्मने नमः नमः कृष्णयति गण्डं अनुसन्धो विभावयेत् नमो निर्मांसदेहाय सुकर्माणशिरोधरे धृतिं न्यसे दक्षबाहो पृष्ठां छायासुताय च तन्मूलसन्धुशूलं च न्यसेदुग्रायते नमः तत्कृपरे न्यसेद्गण्डे नित्यनन्दायते नमः वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत् ध्रुवं तङ्गुली मूलसन्धौ कृष्णायते नमः व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च हर्षणं तन्मूलसन्धौ भूतसन्तापिने नमः तत्पूर्परे न्यसेद्वज्रं सानन्दाय नमोऽस्तुते सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्रये नमः व्यतिपातं कराग्रेषु न्यसेत्कालविकृते नमः वरीयांसां दक्षपार्श्वो सन्धुकालात्मने नमः परिघं भावेद्वाम पार्श्वसन्धो नमोऽस्तुते न्यसेद्दक्षोरुसन्धौ च शिवं च कालसाक्षिणे तज्जानो भावे सिद्धिं
महादेहाय ते नमः साध्यं नशे च तद्गुल्फौ सन्धौ घोराय ते नमः नशे तत्तुङ्गली सन्धौ शुभं रौद्राय ते नमः नशेद्वामारुसन्धौ च शुक्लकालविदे नमः ब्रह्मयोगं तज्जानो नशेच्छद्योगिने नमः ऐन्द्रं तद्गुल्फसन्धौ च योगाधीशाय ते नमः नशेततङ्गुलीसन्धौ नमो भव्याय वैधृतां चर्मणि भवकर्णं भावे जन्मनो नमः बालवं भावेद्रक्त्रे संहारक नमोऽस्तुते कौलवं भावेदस्ते नमस्ते सर्वभक्षणे तैतिलं भावे नमसे आममांसप्रियाय ते गरं नशे त्वत्पायां च सर्वग्रासाय ते नमः नशेद्वणिजं मञ्जायां सर्वान्तक नमोऽस्तुते वीर्ये विभावये द्विष्टां नमो मन्युग्रतेजसे रुद्रमित्रपितृवसु वारिणेयाताशपञ्च च मुहूर्तांश्च दक्षपाद नखेषु भावे नमः खगेशाय च खस्थाय खेचराय स्वरूपिणे पुरुहूतशतमखे विश्ववेदो विदुस्तथा मुहूर्ताश्च वामपाद नखेषु भावे नमः सत्यव्रताय सत्याय नित्यसत्याय ते नमः सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तुते वहने नक्तञ्चराश्चैव वारुणाय यमनुर्नकां मुहूर्ताश दक्षहस्त नखेषु भावे नमः लग्नोदयाय दीर्घाय मार्गणे दक्षदृष्टये वक्राय चातिक्रूराय नमस्ते वामदृष्टये वामहस्तनकृवेशन्त्य वर्णेशाय नमोऽस्तुते गिरिसाहिर्बुध्यपूषा जपस्तत्रास्त्राश भावयेत् राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोऽस्तुते यमाग्निचन्द्रादितिज विधातृश्च विभावयेत् ऊर्ध्वं हस्तदक्षनखेष्वत्य कालाय ते नमः तुलोचास्ताय सौम्याय नक्रकुम्भगृहाय च समीरत्वजष्टजीवाश्च विष्णुतिग्माद्युतिन्यसेत् ऊर्ध्ववामहस्ते नखेष्वन्यग्रहनिवारणे तुष्टाय वरिष्ठाय नमो राहुसखाय च रविवारं ललाटे च नशेत् भीमदशे नमः सोमवारं नशेदास्ये नमो मृत्प्रियाय च भौमवारं नशे स्वान्ते नमो ब्रह्मस्वरूपिणे मेधश्चं नशे सौम्यवारं नमो जीवस्वरूपिणे वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे भृगुवारमलद्वारे नमः प्रलयकारिणे पादयोः शनिवारं च निर्मांसाय नमोऽस्तुते घटिकान्यस्येत् केशेषु नमस्ते सूक्ष्मरूपिणे कालरूपं नमस्तेस्तु सर्वपापप्रणाशकः त्रिपुरस्य वदार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालन्युनाय ते नमः कालहेतु नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषति महाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरां दातारं सर्वभव्यानां भक्तानाम् अभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं सर्वेषां मे भूतानां सुखदां साधनमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं
मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् अकालमृत्युहरणमपमृत्युनिवारणम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालरूपेण संसार भक्ष्यन्तं महग्रहम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् दुर्निक्षं स्थूलरूपं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् कालस्य वशगा सर्वे न कालः कस्यचिद्वशः तस्मात् त्वं कालपुरुषं प्रणतोऽस्मि शनैश्चरम् कालदेव जगत् सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवता चण्डीषु रुद्रदा कन्या क्रान्तचण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः चण्डीशः सुप्तसंयुक्तो जिह्वायां ललितः पुनः शतजस्तामसेषोभिः स्थिरात्मा विद्युतायुतः नमोऽनन्तो मनोरित्येष शनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनोमीनं जपे नरः यः पठे शृणुयादपि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्युभयं चैव सद्वर्षावधिपो प्रिये ज्वरा सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकाः दिवा सौरिं स्मरेत्रात्रो महाकालं यजन् पठेत् जन्मच्छेदासौरिर्जपेदेत् सहस्रकां वेदके वामवेदे वा जपे अर्धसहस्रकां द्वितीये द्वादशे मन्दे तनोवाचाष्टमीपि वा तद्रासो भवेद्यावत् पठेत्तावद्दिनावधि चतुर्थे दशमे वापे सप्तमे नवपञ्चमे गोचरे जन्म लग्नेशे दशासन्तर्दशासु च गुरुलाघव ज्ञानेन पठेद्दावृत्तिसंख्यका शतमेकान्त्रयं वामं सद्युग्मं कदाचन आपदस्तस्य न स्यान्ते पापानि च भयं भवेत् महाकालये पीठे अथवा जलसन्निधौ पुण्यक्षेत्रे स्थमूले तैलकुम्भाग्रतो गृहे नियमेकवत्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहम् परं स्वस्थयनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधम् कालक्रमेण कथितं न्यासक्रमसमन्वितं प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं नाग्रतो च ज्वलाद्वायुर्देशे देशान्तरेऽथवा नाकाले मरणं तेषां नापमृत्युभयं भवेत् आयुर्वर्षशतं साग्रं भवन्ति चिरजीविनः नान्तः परतरं स्तोत्रं शनितुष्टिकरं महत् शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोद्दितं तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मनो हितं कथनीयं महादेवी नैवा भक्तस्य कस्यचित् ॐ महाकालसन्मृत्युञ्जयाय नमः नीलाद्रिशोभाचितदिव्यमूर्तिः खड्गो त्रिदण्डी शरचापहस्तः शम्भुर्महाकालशनिः पुरारिर्जयत्यशेषासुरनाशकारी मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्धितां पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारका अल्पमृत्युविनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं तव मूर्तिर्प्रभेदस्य महाकालस्य साम्प्रतं शनिर्मृत्युञ्जयस्तोत्रं ब्रूहि मे नेत्रजन्मनः अकालमृत्युहरणम् अपमृत्युनिवारणम् शनिमन्त्रप्रभेदायै
तैर्युक्तां यस्तवं शुभां प्रतीनां चतुर्यन्तां नमोऽन्ताम् अनुनायुतां। श्रीशङ्कर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनै मृत्युञ्जयस्तोत्रं प्रवक्ष्यामि तवद्धुना। सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्निवारणं शरीरारोग्यकरणं आयुवृद्धिकरं नृणाम्। यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितां सर्वतन्त्रेषु तत्शृणुष्व महेश्वरी। ऋषिन्यासां करन्यासां देहन्यासां समाचरेत् महोग्रं मूर्धनि विन्यस्य मुखे वैवस्वतं न्यसेत् गले तु विनियस्येन्मन्दं बाहुवोर्महाग्रहं न्यसेत् हृदि न्यसेन्महाकालं गुह्ये कृशतनं न्यसेत् जानवोत्तुण्डुचरं न्यस्य पादयोस्तु शनैश्चरम् एवं न्यासविधिः कृत्वा पश्चात् कालात्मनः शनैः न्यासं ध्यानं प्रवक्ष्यामि तनौ सर्वार्पणेन्नरः कल्पादियुगभेदाश्च करन्यासरूपिणः कालात्मनो नशेर्गात्रे मृत्युञ्जय नमोऽस्तु ते। मनवन्त्राणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः। भावयेत् प्रभाद्यब्दान् शीर्षे कालजिते नमः। नमस्ते नित्यसेव्याय विनश्ये दयने भ्रुवौ शौर्ये च नमस्तेस्तु दयोर्विनशेत्तून्। श्रावणं भावये रक्षोर्नमः कृष्णविभाय च महोग्राय नमो भारदं तथा श्रवणयोर्नशेत् नमो वैदुर्निरीक्षाय चाश्विनां विनशेन्मुखे नमो नीलमयूखाय ग्रीवायां कार्तिकं नशेत् मार्गशीर्ष नशेत् बाहुर्महारौद्राय ते नमः। ऊर्ध्वलोकनिवासाय पौषं तु हृदये नशेत् नमः कालप्रबोधाय माघं वोचोदयनेर्यशेत् मन्दगाय नमो मेढ्रे नश्येत् फाल्गुनं तथा ऊर्वयोर्नश्येत् चैत्रमासं नमः शिवोत्सभवाय च वैशाखं विर्येश्जान्वोर्नमः संवर्तकाय च जङ्घयोर्भावे ज्येष्ठं भैरवाय नमस्तथा आषाढां पाद्योश्चैव शनये च नमस्तथा कृष्णपक्षं च क्रूराय नमः आपदमस्तके नशेदाशीर्ष पादान्ते शुक्लपक्षं ग्रहाय च नैषेन्मूलं पादयोश्च ग्रहाय शनये नमः। नमः सर्वजिते चैव तोयं सर्वाङ्गुलौ नशेत् न्यसेद्गुल्फदयोर्विश्वं नमः शुष्कतराय च विष्णुभं भावे जङ्घु भये शिष्टतमायते जानयोद्वये धनिष्ठां च नशेत् कृष्णरुचे नमः उर्द्वये वारुणान्यशेत् कालभृते नमः पूर्वाभाद्रं नशेत् मेढ्रे जटाजूटधराय च पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा रेवतीं च नशेन्नाभो नमो मन्दचराय च गर्भदेशे नशेद्दस्त्रां नमः श्यामतराय च नमो भोगस्त्रजे नित्यं यमं स्तनयुगे नशेत् नशेषत्कृतिकां हृदये नमस्तेलप्रियाय च रोहिणीं भावे धस्ते नमस्ते खड्गधारिणे मृगं नशेषत्तद्वामा हस्ते त्रिदण्डो नशिताय च दक्षोर्धभावे दौद्रं नमो वै बाणधारिणे पुनर्वसुर्मूर्धिं नमो वै चापधारिणे तिष्यं नशेद्वक्षबाहो नमस्ते हरमण्डवे सार्पं नशेद्वामबाहो चोग्रचापाय ते नमः मघां विभावेत् कण्ठे
नमस्ते भस्मधारणे मुखे नशेद्भगर्यक्ष च नमः क्रूरग्रहाय च भावेद् रक्षनाशायां मरणमाणस्य योगिने भावेद् वामनाशायां हस्तरक्षं धारणे नमः त्वष्ट्राणं नक्षते दक्षकर्णे कृशान्न प्रियायते स्वातिं न्यसेद् वामकर्णे नमो ब्रह्ममयाय च विशाखां च दक्षनेत्रे नमस्ते ज्ञानदृष्टये मैत्रं न्यसेद् वामनेत्रे नमोऽन्धलोचनाय ते साक्रं न्यसेद् शिरसे नमः संवर्तकाय च विषकुम्भं भावे शीर्षे सन्धुकलायते प्रीतियोगं भ्रवो सन्धौ महामन्दं नमोऽस्तुते नेत्रयोः सन्धावायुष्मा योगं भीष्मायते नमः सौभाग्यं भावे नाशा सन्धुलानशनाय च शोभनं भावेत् कर्णे सन्धुप्रिण्यात्मने नमः नमः कृष्णयति गण्डं अनुसन्धो विभावयेत् नमो निर्मांसदेहाय सुकर्माणशिरोधरे धृतिं न्यसे दक्षबाहो पृष्ठां छायासुताय च तन्मूलसन्धुशूलं च न्यसेदुग्रायते नमः तत्कृपरे न्यसेद्गण्डे नित्यानन्दायते नमः वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत् ध्रुवं तङ्गुले मूलसन्धौ कृष्णायते नमः व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च हर्षणं तन्मूलसन्धौ भूतसन्तापिने नमः तत्पूर्परे न्यसेद्वज्रं सानन्दाय नमोऽस्तुते सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः व्यतिपातं कराग्रेषु न्यसेत्कालविकृते नमः वरीयांसां दक्षपार्श्वो सन्धुकालात्मने नमः परिघं भावेद्वाम पार्श्वसन्धो नमोऽस्तुते न्यसेद्दक्षोरुसन्धौ च शिवं च कालसाक्षिणे तज्जानो भावे सिद्धिं महादेहाय ते नमः साध्यं नशेच्च तद्गुल्फौ सन्धुघोराय ते नमः नशेतत्तुङ्गली सन्धौ शुभं रौद्राय ते नमः नशेद्वामारुसन्धौ च शुक्लकालविदे नमः ब्रह्मयोगं तज्जानो नशेत्सद्योगिने नमः ऐन्द्रं तद्गुल्फसन्धौ च योगाधीशाय ते नमः नशेतत्तुङ्गलीसन्धौ नमो भव्याय वैधृतां चर्मणि भवकर्णं भावेज्जन्मनो नमः बालवं भावेद्रक्त्रे संहारक नमोऽस्तुते कौलवं भावेदस्ति नमस्ते सर्वभक्षणे तैतिलं भावे नमसे आममांसप्रियायते गरं न्यसेत्वत्पायां च सर्वग्रासाय ते नमः नसेद्वणिजं मञ्जायां सर्वान्तक नमोऽस्तुते वीर्ये विभावयेद्विष्टां नमो मन्युग्रतेजसे रुद्रमित्रपितृवसु वारिणेयाताशपञ्च च मुहूर्तांश्च दक्षपाद नखेषु भावे नमः खगेशाय च खस्थाय खेचराय स्वरूपिणे पुरुहूतशतमखे विश्ववेदो विदुस्तथा मुहूर्ताश्च वामपाद नखेषु भावे नमः सत्यव्रताय सत्याय नित्यसत्याय ते नमः सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तुते वह्नि नक्तञ्चराश्चैव वारुणाय यमनुर्नकां मुहूर्ताश्च दक्षहस्त नखेषु भावे नमः लग्नोदयाय दीर्घाय मार्गणे दक्षदृष्टये वक्राय चातिक्रूराय नमस्ते वामदृष्टये वामहस्तनकृवेशन्त्य वर्णेशाय नमोऽस्तुते गिरिसाहिर्बुध्यपूषा जपस्तत्रास्त्राश भावयेत् राशिभोक्त्रे राशिगाय राशिभ्रमणकारणे राशिनाथाय राशीनां फलदात्रे नमोऽस्तुते यमाग्रिचन्द्रादितिज विधातृश्च विभावयेत्
ऊर्ध्वं हस्तदक्षनखेष्वत्य कालाय ते नमः तुलोचास्ताय सौम्याय नक्रकुम्भगृहाय च समीरत्वजष्टजीवाश्च विष्णुतिग्माद्युतिन्यसे ऊर्ध्ववामहस्ते नखेष्वन्यग्रहनिवारणे तुष्टाय वरिष्ठाय नमो राहुसखाय च रविवारं ललाटे च नशे भीमदशे नमः सोमवारं नशेदास्ये नमो मृतप्रियाय च भौमवारं नशे स्वान्ते नमो ब्रह्मस्वरूपिणे मेधष्टं नशे सौम्यवारं नमो जीवस्वरूपिणे वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे भृगुवारमलद्वारे नमः प्रलयकारिणे पादयोः शनिवारं च निर्मांसाय नमोऽस्तुते घटिकान्यस्येत् केशेषु नमस्ते सूक्ष्मरूपिणे कालरूपं नमस्तेस्तु सर्वपापप्रणाशकः त्रिपुरस्य वदार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालन्यूनाय ते नमः कालहेतु नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषति महाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरां दातारं सर्वभव्यानां भक्तानाम् अभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं सर्वेषां मे भूतानां सुखदां साधनमव्ययम् मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं अकालमृत्युहरण मृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसार भक्ष्यन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निक्षं स्थूलरूपं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगा सर्वे न कालः कस्यचिद्वशः तस्मात् त्वं कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवता चण्डीषु रुद्रदा कन्या क्रान्तचण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः चण्डीशः शुक्तसंयुक्तो जिह्वायां ललितः पुनः शतजस्तामसेषोभिः स्थिरात्मा विद्युतायुतः नमोऽनन्तो मनोरित्येष शनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनोमीनं जपेन्नरः यः पठे शृणुयादपि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्युभयं चैव सद्वर्षावधिपो प्रिये ज्वरा सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकाः दिवा सौरिं समरित्रात्रो महाकालं यजन् पठेत् जन्मच्छेदा सौरिर्जपेदेत् सहस्रकां वेदके वामवेदे वा जपे अर्धसहस्रकां द्वितीये द्वादशे मन्दे तनोवाचाष्टमीपि वा तद्रासो भवेद्यावत् पठेत्तावद्दिनावधि चतुर्थे दशमे वापे सप्तमे नवपञ्चमे गोचरे जन्म लग्नेशे दशासन्तर्दशासु च गुरुलाघव ज्ञानेन पठेद्दावृत्तिसंख्यका शतमेकान्त्रयं वामं सद्युग्मं कदाचन आपदस्तस्य नश्यान्ते
पापानि च भयं भवेत्। महाकालये पीठे अथवा जलसन्निधौ पुण्यक्षेत्रे स्थमूले तैलकुम्भाग्रतो गृहे नियमेकवत्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहम्। परं स्वस्तयनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधम्। कालक्रमेण कथितं न्यासक्रमसमन्वितं प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयम्। नाग्रतो च जलाद्वायुर्देशे देशान्तरेऽथवा नाकाले मरणं तेषां नापमृत्युभयं भवेत्। आयुर्वर्षशतं साग्रं भवन्ति चिरजीविनः। नान्तः परतरं स्तोत्रं सनितुष्टिकरं महत् शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोद्दितं। तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मनो हितं कथनीयं महादेवी नैवा भक्तस्य कस्यचित्। ॐ महाकालसन्मृत्युञ्जयाय नमः। नीलाद्रिशोभाचितदिव्यमूर्तिः खड्गो त्रिदण्डी शरचापहस्तः शम्भुर्महाकालशनिः पुरारिर्जयत्यशेषासुरनाशकारी। मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्धितं। पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारका अल्पमृत्युविनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं। तौ मूर्तिर्प्रभेदस्य महाकालस्य साम्प्रतं सनिर्मृत्युञ्जयस्तोत्रं ब्रूहि मे नेत्रजन्मनः। अकालमृत्युहरणम् अपमृत्युनिवारणं शनिमन्त्रप्रभेदायैर्तैर्युक्तं यस्तवं शुभं प्रतीनां चतुर्यन्तां नमोऽन्तं अनुनायुतं। श्रीशङ्कर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जयस्तोत्रं प्रवक्ष्यामि तवद्धुना। सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्निवारणं शरीरारोग्यकरणं आयुवृद्धिकरं नृणाम्। यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वतन्त्रेषु तत्शृणुष्व महेश्वरी। ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् महोग्रं मूर्धनि विन्यस्य मुखे वैवस्वतं न्यसेत्। गले तु विन्यस्येन्मन्दं बाहुवोर्महाग्रहं न्यसेत्। हृदि न्यस्येन्महाकालं गुह्ये कृशतनं न्यसेत्। जानवो तुण्डुचलं न्यस्य पादयोस्तु शनैश्चरम्। एवं न्यासविधिः कृत्वा पश्चात् कालात्मनः शने न्यासं ध्यानं प्रवक्ष्यामि तनौ सर्वार्पणेन्नरः। कल्पादियुगभेदाश्च करन्यासरूपिणः कालात्मनो नशेद्गात्रे मृत्युञ्जय नमोऽस्तुते। मनवन्त्राणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः। भावयेत् प्रभाद्यब्दान् शीर्षे कालजिते नमः। नमस्ते नित्यसेव्याय विनश्ये दयने भ्रुवौ शौर्ये च नमस्तेस्तु दयोर्विनशेत्तून्। श्रावणं भावये रक्षोर्नमः कृष्णविभाय च महोग्राय नमो भारदं तथा श्रवणयोर्नसेत्। नमो वैदुर्निरीक्षाय चाश्विनां विनशेन्मुखे। नमो नीलमयूखाय ग्रीवायां कार्तिकं नसेत्।
मार्गशीर्ष नशेत् ब्राह्मोर्महारुद्राय ते नमः। ऊर्ध्वलोक निवासाय पौषं तु हृदये नशेत् नमः। कालप्रबोधाय माघं वोचोदिनिर्यसेत् मन्दगाय नमो मेढ्रे नश्येत् फाल्गुनं तथा। ऊर्वयोर्नश्येत् चैत्रमासं नमः शिवोत्सभवाय च। वैशाखं वीर्येश्जानुर्नमः संवर्तकाय च। जङ्घयोर्भावे ज्येष्ठं भैरवाय नमस्तथा। आषाढां पाद्योश्चैव शनये च नमस्तथा। कृष्णपक्षं च क्रूराय नमः आपदमस्तके। नशेदाशीर्ष पादान्ते शुक्लपक्षं ग्रहाय च। नैषेन्मूलं पादयोश्च ग्रहाय शनये नमः। नमः सर्वजितैश्चैव तोयं सर्वाङ्गुलौ नशेत्। न्यषेद्गुल्फदयोर्विश्वं नमः शुष्कतराय च। विष्णुभं भावे जङ्घु भये शिष्टतमायते। जानयोद्वये धनिष्ठां च नशेत् कृष्णरुचे नमः। उरुद्वये वारुणान्यशेत् कालभृते नमः। पूर्वाभाद्रं नशेत् मेढ्रे जटाजूटधराय च। पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा। रेवतीं च नशेन्नाभो नमो मन्दचराय च। गर्भदेशे नशेद्दस्त्रां नमः श्यामतराय च। नमो भोगस्त्रजे नित्यं यमं स्तनयुगे नशेत्। नशेषत्कृतिकां हृदये नमस्तैलप्रियाय च। रोहिणीं भावे धस्ते नमस्ते खड्गधारिणे। मृगं न्यशेषत्तद्वाम हस्ते त्रिदण्डो नशिताय च। दक्षोर्धभावे दौद्रं नमो वै बाणधारिणे। पुनर्वसुर्मूर्धिं नमो वै चापधारिणे। तिष्यं नशेद्वक्षबाहो नमस्ते हरमण्यवे। सर्पं नशेद्वामबाहो चोग्रचापाय ते नमः। मघां विभावेत्कण्ठे नमस्ते भस्मधारिणे। मुखे नशेद्भगर्यक्ष च नमः क्रूरग्रहाय च। भावेद्रक्षनाशायां मरणमाणस्य योगिने। भावेद्वामनाशायां हस्तर्क्षं धारिणे नमः। त्वष्ट्राणं नक्षते दक्षकर्णे कृशान्नप्रियायते। स्वातिं नशेद्वामकर्णे नमो ब्रह्ममयाय च। विशाखां च दक्षनेत्रे नमस्ते ज्ञानदृष्टये। मैत्रं नशेद्वामनेत्रे नमोऽन्धलोचनाय ते। साक्रं नशेदशिरसे नमः संवर्तकाय च। विषकुम्भं भावे शीर्षे सन्धुकलायते। प्रीतियोगं भ्रवो सन्धौ महामन्दं नमोऽस्तुते। नेत्रयोः सन्धावायुष्मा योगं भीष्मायते नमः। सौभाग्यं भावे नाशा सन्धुलानशनाय च। शोभनं भावेत्कर्णे सन्धुप्रिण्यात्मने नमः। नमः कृष्णयति गण्डं अनुसन्धो विभावयेत्। नमो निर्मांसदेहाय सुकर्माणशिरोधरे। धृतिं न्यसेदक्षबाहो पृष्ठं छायासुताय च। तन्मूलसन्धुशूलं च न्यसेदुग्रायते नमः। तत्क्रूपरे न्यसेद्गण्डे नित्यानन्दायते नमः। वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत्। ध्रुवं तङ्गुले मूलसन्धौ कृष्णायते नमः। व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च। हर्षणं तन्मूलसन्धौ भूतसन्तापिने नमः। तत्क्रूरपरे न्यसेद्वज्रं सानन्दाय नमोऽस्तुते। सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः। व्यतिपातं कराग्रेषु न्यसेत्कालविकृते नमः। वरीयांसां दक्षपार्श्वो सन्धुकालात्मने नमः। परिघं भावेद्वाम पार्श्वसन्धो नमोऽस्तुते। न्यसेद्दक्षोरुसन्धौ च शिवं च कालसाक्षिणे। तज्जानो भावे सिद्धिं महादेहाय ते नमः।
साध्यं नशेच्च तद्गुल्फौ शन्धुघोराय ते नमः नशेतत्तुङ्गली सन्धौ शुभं रौद्राय ते नमः नशेद्वामारुसन्धौ च शुक्लकालविदे नमः ब्रह्मयोगं तज्जानो नशेच्छद्योगिने नमः ऐन्द्रं तद्गुल्फसन्धौ च योगाधीशाय ते नमः नशेतत्तुङ्गलीसन्धौ नमो भव्याय वैधृतां चर्मणि भवकर्णं भावे जन्मनो नमः बालवं भावेद्रत्रे संहारक नमोस्तुते कौलवं भावेदस्ति नमस्ते सर्वभक्षणे तैतिलं भावे नमसे आम मांस प्रियाय ते गरं नशेत्वत्पायां च सर्वग्रासाय ते नमः नशेद्वणिजं मञ्जायां सर्वान्तक नमोस्तुते वीर्ये विभावये द्विष्टं नमो मन्युग्रतेजसे रुद्रमित्रपितृवसु वारिणेयाताशपञ्च च मुहूर्तांश्च दक्षपाद नखेषु भावे नमः खगेशाय च खस्थाय खेचराय स्वरूपिणे पुरुहूत शतमखे विश्ववेदो विदुस्तथा मुहूर्ताश्च वामपाद नखेषु भावे नमः सत्यव्रताय सत्याय नित्यसत्याय ते नमः सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोस्तुते वहने नक्तञ्चराश्चैव वारुणाय यमनुर्नकां मुहूर्ताश दक्षहस्त नखेषु भावे नमः लग्नोदयाय दीर्घाय मार्गणे दक्षदृष्टये वक्राय चातिक्रूराय नमस्ते वामदृष्टये वामहस्तनकृवेशन्त्य वर्णेशाय नमोस्तुते गिरिसाहिर्बुध्यपूषा जपस्तत्रास्त्राश भावयेत् राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोस्तुते यमाग्निचन्द्रादितिज विधातृश्च विभावयेत् ऊर्ध्वं हस्तदक्षनखेष्वत्य कालाय ते नमः तुलोचास्ताय सौम्याय नक्रकुम्भगृहाय च समीरत्वजष्टजीवाश्च विष्णुतिग्माद्युतिन्यसेत् ऊर्ध्ववामहस्ते नखेष्वन्यग्रह निवारणे तुष्टाय वरिष्ठाय नमो राहुसखाय च रविवारं ललाटे च नशेत् भीमदशे नमः सोमवारं नशेदास्ये नमो मृत्युप्रियाय च भौमवारं नशेष्वान्ते नमो ब्रह्मस्वरूपिणे मेधष्ट्यं नशे सौम्यवारं नमो जीवस्वरूपिणे वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे भृगुवारमलद्वारे नमः प्रलयकारिणे पादयोः शनिवारं च निर्मांसाय नमोस्तुते घटिकान्यस्येत् केशेषु नमस्ते सूक्ष्मरूपिणे कालरूपं नमस्तेस्तु सर्वपापप्रणाशकः त्रिपुरस्य वदार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालन्युनाय ते नमः कालहेतु नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषति महाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरां दातारं सर्वभव्यानां भक्तानाम् अभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं सर्वेषां मे भूतानां सुखदां साधमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं
कारणं सुखदुःखानां भावाभावस्वरूपिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चराम् अकालमृत्युहरणमवमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चराम् कालरूपेण संसार भक्ष्यन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चराम् दुर्निक्षं स्थूलरूपं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चराम् ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चराम् कालस्य वशगा सर्वे न कालः कस्यचिद्वशः तस्मात् त्वं कालपुरुषं प्रणतोऽस्मि शनैश्चराम् कालदेव जगत् सर्वं काल एव विलीयते कालरूपं स्वयं स्वम्भुः कालात्मा ग्रहदेवता चण्डीषु रुद्रदा कन्या क्रान्तचण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः चण्डीशः सुप्तसंयुक्तो जिह्वायां ललितः पुनः शतजस्तामसेषोभिः स्थिरात्मा विद्युतायुतः नमोऽनन्तो मनोरित्येष शनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनोमेनं जपेन्नरः यः पठे शृणुयादपि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्युभयं चैव सद्वर्षावधिपो प्रिये ज्वरा सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकाः दिवा सौरिं स्मरेत्रात्रो महाकालं यजन् पठेत् जन्मच्छेदा सौरिर्जपेदेत् सहस्रकाम् वेदके वामवेदे वा जपे अर्धसहस्रकाम् द्वितीये द्वादशे मन्दे तनोवाचाष्टमीपि वा तद्रासो भवेद्यावत् पठेत्तावद्दिनावधि चतुर्थे दशमे वापे सप्तमे नवपञ्चमे गोचरे जन्म लग्नेशे दशासन्तर्दशासु च गुरुलाघव ज्ञानेन पठेद्दावृत्तिसंख्यका शतमेकान्त्रयं वामं सद्युग्मं कदाचन आपदस्तस्य न स्यान्ते पापानि च भयं भवेत् महाकालये पीठे अथवा जलसन्निधौ पुण्यक्षेत्रे स्थमूले तैलकुम्भाग्रतो गृहे नियमेकवत्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहम् परं स्वस्थयनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधं कालक्रमेण कथितं न्यासक्रमसमन्वितं प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं नाग्रतो च ज्वलाद्वायुर्देशे देशान्तरेऽथवा नाकाले मरणं तेषां नापि मृत्युभयं भवेत् आयुर्वर्षशतं साग्रं भवन्ति चिरजीविनः नान्तः परतरं स्तोत्रं सलितुष्टिकरं महत् शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोद्दितं तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मनो हितं कथनीयं महादेवी नैवा भक्तस्य कस्यचित्।